रेकॉर्डिंग सुरू कर सकते। Yes. Today now I will be singing the entire Shri Shri Chaurashtakam composed by Bilva Mangala Thakura. Song name is Vraje Prasiddham Navaneeta Chauram. Vraje Prasiddham Navaneeta Chauram Gopangananam cha Dukula Chauram Aneka Janmarjita Papa Chauram Chauragraganyam Purusham Namami. Shri Radhikaya Hridayasya Chauram Navambuda Shyamalakanti Chauram Padashritanam cha samasta chauram Chauragraganyam Purusham Namami. Akinchani kritya padashritam ya karoti bhikshum patigehahinam केनाप्यहो भीषण चौर ईदृक् दृष्टश्रुतो वा न जगत्त्रयेऽपि। यदीय नामापि हरत्यशेषं गिरिप्रसारानपि पापराशिन् आश्चर्यरूपो ननु चौर ईदृक् दृष्टश्रुतो वा न मया कदापि। धनं च मानं च ततेन्द्रियाणि प्राणांश्च हृत्वा मम सर्वमेव पलायसे कुत्र द्रुतोऽद्य चौर त्वं भक्तिदाम्नासि मया निरुद्ध। चिनसि घोरं यमपाशबन्धं भिनसि भीमं भवपाशबन्धं चिनसि सर्वस्य समस्तबन्धं नैवात्मनो भक्तकृतं तु बन्धं मनमानसे तामसराशि घोरे कारागृहे दुःखमये निबद्ध। लभस्व हे चौर हरे चिराय स्वचौर्य दोषोचितमेव दण्डम्। कारागृहे वस सदा हृदये मदीये मद्भक्तिपाशदृढबन्धन निश्चलः सन् त्वां कृष्ण हे प्रलयकोटिशतान्तरेऽपि सर्वस्य चौरहृदयान् नहि मोचयामि। हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे हरे।